ओम श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 84तमः पाठः कथापाठः प्रवृत्तः। अस्मिन् 84तमे पाठे वयं तत्र द्राडृध्राडृविसरणे षाडृश्लाघायाम् इति त्रीन् इमान् धातून् आत्मनेपदिनः पठितवन्तः। तदनन्तरं गड्यन्ताः परस्मैपदिनः आरब्धाः। तेषु शौटृ इति धातोः आरभ्य तत्र म्लेटृ म्रेडृ इति धातुद्वयं यावत् पठितं। तदनन्तरम् एदितधातुद्वयं पठितं। चटे कटे चटे च वर्षावरणयोः अर्थयोः। तत्र एदित्वस्य फलं तु विशिष्य लिटि दृष्टम् अस्माभिः। तत्र लिटिन लुङि दृष्टः। तत्र हन्यन्तक्षणश्वस जागरणिष्वेदितामित्यनेन सूत्रेण तत्र नाम वृद्धेः निषेधः एतेन सूत्रेण अस्माभिः पठितः। तत्र उक्तं हमयान्तस्य क्षणादेः ण्यन्तस्य श्वयतेः इदितश्च वृद्धिर्न स्यात्। एदितश्च वृद्धिर्न स्यात् इडादौ सिचि तेन अकटीत् इत्यादीनि एव रूपाणि अकाटीत् इत्यादीनि रूपाणि तु न भवन्ति इति तत्र पठितं। ततः अटपटगतौ इत्यतः आरभ्य तत्र षिट अनादरे एतद्धातुं यावत् अस्माभिः धातवः पठिताः। एतेषु तदेव अटपटगतौ रटपरिभाषणे लट बाल्ये षट रुजाविशरणगत्यवसाधनेषु वटवेष्टने खिटत्रासे षिट अनादरे इत्येवं तत्र एते धातवः पठिताः। एतेषां रूपाणि अस्माभिः उक्तानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। सकृत् पठामः। आम्। किटकिटत्रास इति यद्यपि इटकिटकटीगतौ इति अग्रे किटधातुः पठ्यते तथाप्यर्थभेदात् पुनरिह पाठः खिटत्रासे किटगतौ चेति पठितुं युक्तम्। षिट षिटेति आद्यस्तालव्यादिः द्वितीयस्तु शोपदेशः इति एतावान् भागः च व्याख्यायाः अस्माभिः स्पृष्टः। नाम एतावत् पर्यन्तः भागः। इदानीम् इतः अग्रे धातवः पठनीयाः वर्तन्ते। किञ्च भ्वादिप्रकरणस्यास्य 85तमस्य पाठस्य अस्माकं क्रमे अधुना आरम्भो भवति। तत्र व्याख्याता इङ्गितं करोति जटझटेति मूले उक्तं पश्यन्तु। जटझटसङ्घाते इति कथयति व्याख्याता। आद्यस्य अवैरूप्यात्
अरै अवैरूप्यापादकात् एषादि नैव तथा नास्ति। अवैरूप्यापादकादेशादित्वात् नाम अत्र अवैरूप्यापादकम् आदेशादित्वं वर्तते। नाम वैरूप्यं नास्ति तत्र। आद्यः वर्णः समानः एव भवति, जकारः एव भवति, तस्य स्थाने यः कोऽपि यत्किमपि परिवर्तनं न भवति। कथयति एत्वाभ्यासलोपौ आद्यस्य अवैरूप्यापादकादेशादित्वात् एत्वाभ्यासलोपौ भवतः इति। परन्तु नाम लिण्निमित्तादेशादिकं न भवति यदङ्गम् इति खलु उच्यते। यत्र अवैरूप्यं भवति, किमपि तस्य परिवर्तनं न भवति, तत्रैव एत्वाभ्यासलोपौ। यत्र तु किञ्चन परिवर्तनं जायते तत्र तु एत्वाभ्यासलोपौ न भवतः। तदेव कथयति द्वितीयस्य तु न इति। अतः जेटतुः इति रूपं प्रथमस्य लिटि भविष्यति, झटतुः इत्यादीनि च रूपाणि द्वितीयस्य झट इत्यस्य च भविष्यन्ति। सम्यक् सकृत् सर्वेषामपि एतेषां रूपाणि वयं वदामः। तत्र जट इत्यस्य भविष्यन्ति रूपाणि जटति जटतः जटन्ति, जटसि जटथः जटथ, जटामि जटावः जटामः। लिटि जजाट जेटतुः जेटुः, जेटिथ जेटथुः जेट, जजाट जजट्ट जेटिव जेटिम। तदनन्तरं लुट् जटिता जटितारो जटितारः जटितासि जटितास्थः जटितास्थः जटितास्थ जटितास्मि जटितास्वः जटितास्मः। लृट् जटिष्यति जटिष्यतः जटिष्यन्ति जटिष्यसि जटिष्यथः जटिष्यथः जटिष्यामि जटिष्यावः जटिष्यामः। तदनन्तरं लोट् जटतु जटतात् जटतां जटन्तु जट जटतात् जटतं जटत जटानि जटाव जटाम। लङ् अजटत् अजटताम् अजटन् अजटः अजटतम् अजटत अजटम् अजटत् अजटाव अजटाम। तदनन्तरं लिङ् जटेत् जटेतां जटेयुः जटेः जटेतं जटेत जटेयं जटेव जटेम। आशीर्लिङ् जट्यात् जट्यास्तां जट्यासुः जट्याः जट्यास्तं जट्यास्त जट्यासं जट्यास्व जट्यास्म। तदनन्तरं लुङ् अजाटीत् नाम अतो हलादिर्लघुः इति स्मर्तव्यम्। अजाटीत् अजटीत् अजाटिष्टाम् अजटिष्टाम् अजाटिषुः अजटिषुः अजाटीः अजटीः अजाटिष्टम् अजटिष्टम् अजाटिष्ट अजाटिष्ट अजटिष्ट अजाटिषि अजटिषि अजाटिष्व अजटिष्व अजाटिष्म अजटिष्म। लृङ् अजटिष्यत् अजटिष्यताम् अजटिष्यन् अजटिष्यः अजटिष्यतम् अजटिष्यत अजटिष्यम् अजटिष्याव अजटिष्याम। सम्यक्। तदनन्तरं झट् इति धातुः तस्य एकं रूपं व्याख्यायां प्रदत्तं किं जझटतुः इति। अत्र एत्वाभ्यासलोपौ न भविष्यतः, यतोहि लिटं निमित्तीकृत्य अत्र आद्यस्य वर्णस्य परिवर्तनं भवति इति भावः। लटि झटति झटतः झटन्ति झटसि झटतः झटथ झटामि झटावः झटामः। लिटि जझाट जझटतुः जझटुः जझटिथ जझटथुः जझट जझाट जझट जझटिव जझटिम एवं रूपाणि। लो अग्रे लुट् लोट् न लुट् झटिता झटितारो झटितारः झटितासि झटितास्थः झटितास्थ झटितास्मि झटितास्वः झटितास्मः। लृट् झटिष्यति झटिष्यतः झटिष्यन्ति झटिष्यसि झटिष्यथः झटिष्यथ झटिष्यामि झटिष्यावः झटिष्यामः। लोट् झटतु झटतात् झटतां झटन्तु झट झटतात् झटतं झटत झटानि झटाव झटाम। लङ्
अझटत् अझटताम् अझटन् अझटः अझटतम् अझटत अझटम् अझटाव अझटाम विधिलिङ् झटेत् झटेतां झटेयुः झटेः झटेतं झटेत झटेयं झटेव झटेम आशीर्लिङ् झट्यात् झट्यास्तां झट्यासुः झट्याः झट्यास्तं झट्यास्त झट्यासं झट्यास्व झट्यास्म लुङ् अतोहरादेर्लघोः स्मर्तव्यम् अझाटीत् अझटीत् अझाटिष्टाम् अझटिष्टाम् अझाटिषुः अझटिषुः अझाटीः अझटीः अझाटिष्टम् अझटिष्टम् अझाटिष्ट अझटिष्ट अझाटिषम् अझटिषम् अझाटिष्व अझटिष्व अझाटिष्म अझटिष्म लृङ् अझटिष्यत् अझटिष्यताम् अझटिष्यन् अझटिष्यः अझटिष्यतम् अझटिष्यत अझटिष्यम् अझटिष्याव अझटिष्याम सम्यक् ततः अग्रे धातुः मूले वर्तते अग्रिमः धातुः भट इति सप्तोत्तरत्रिशततमः धातुः भट भृतौ इति भृतिकर्म भृत्यकर्म भवति खलु तदर्थे अयं धातुः भवति लट् मूले नैव मूले यत्किमपि रूपं न दत्तं धातोः निर्देशः एव कृतः तावदेव अतः भटति भटतः भटन्ति भटसि भटतः भटथः भटथ भटामि भटावः भटामः लिट् बभाट बभटतुः बभटुः अत्रापि एत्वाभ्यासलोपौ न भवतः यतोहि लिटं निमित्तीकृत्य आदेशः जायते आद्यस्य वर्णस्य अतः बभाट बभटतुः बभटुः बभटिथ बभटथुः बभट बभाट बभट बभटिव बभटिम लुट् भटिता भटितारो भटितारः भटितासि भटितास्थः भटितास्थः भटितास्मि भटितास्वः भटितास्मः लृट् भटिष्यति भटिष्यतः भटिष्यन्ति भटिष्यसि भटिष्यथः भटिष्यथ भटिष्यामि भटिष्यावः भटिष्यामः लोट् भटतु भटतात् भटतां भटन्तु भट भटतात् भटतं भटत भटानि भटाव भटाम लङ् अभटत् अभटताम् अभटन् अभटः अभटतम् अभटत अभटम् अभटाव अभटाम लिङ् भटेत् भटेतां भटेयुः भटेः भटेतं भटेत भटेयं भटेव भटेम आशीर्लिङ् भट्यात् भट्यास्तां भट्यासु भट्याः भट्यास्तं भट्यास्त भट्यासं भट्यास्व भट्यास्म ततः तत्र लुङ् लकारः अभाट् अत्रापि अतोहलादेर्लघोः अभाटीत् अभटीत् अभाटिष्टाम् अभटिष्टाम् अभाटिषुः अभटिषुः अभाटीः अभटीः अभाटिष्टम् अभटिष्टम् अभाटिष्ट अभटिष्ट अभाटिषम् अभटिषम् अभाटिष्व अभटिष्व अभाटिष्म अभटिष्म लृट् अभटिष्यत् अभटिष्यताम् अभटिष्यन् अभटिष्यः अभटिष्यतम् अभटिष्यत अभटिष्यम् अभटिष्याव अभटिष्याम सम्यक् अग्रे धातुः वर्तते तट इति तट उत्स्राये इत्यस्ति तत्र आम् अत्र अभ्यासस्य आद्यस्य आदेशः न भवति नाम वैरूप्यत्वं न भवति अतः एत्वाभ्यासलोपौ भवतः लिटि आदौ लटः रूपाणि वदामः तटति तटतः तटन्ति तटसि तटथः तटथ तटामि तटावः तटामः लिटि तताट तेटतुः तेटुः तेटिथ तेटथुः तेट तताट ततट तत् नैव पुनः वदामि उत्तमपुरुषं तताट ततट तेटिव तेटिम लुट् तटिता तटितारो तटितारः तटितासि तटितास्थः तटितास्थ तटितास्मि तटितास्वः तटितास्मः लृट् तटिष्यति तटिष्यतः तटिष्यन्ति तटिष्यसि तटिष्यथः तटिष्यथ तटिष्यामि तटिष्यावः तटिष्यामः
लोट् तटतु तटतात् तटतां तटन्तु तटतटतात् तटतं तटत तटानि तटाव तटाम लङ् अतटत् अतटताम् अतटत् अतटताम् अतटन् अतटः अतटतम् अतटता अतटम् अतटाव अतटाम विधिलिङ् तटेत् तटेतां तटेयुः तटेः तटेतं तटेत तटेयं तटेव तटेम आशीर्लिङ्ग् तट्यात् तट्यास्तां तट्यासुः तट्याः तट्यास्तं तट्यास्त तट्यासं तट्यास्व तट्यास्म ततः अतोहलादेर्लघुः इति स्मर्तव्यं लुङि अताटीत् अतटीत् अताटिष्टाम् अतटिष्टाम् अताटिषुः अतटिषुः अताटीः अतटीः अताटिष्टम् अतटिष्टम् अताटिष्ट अतटिष्ट अताटिषम् अतटिषम् अताटिष्व अतटिष्व अताटिष्म अतटिष्म लृङ् अतटिष्यत् अतटिष्यताम् अतटिष्यन् अतटिष्यः अतटिष्यतम् अतटिष्यत अतटिष्यम् अतटिष्याव अतटिष्याम अग्रे मूले धातुः वर्तते खटकाङ्क्षायां काङ्क्षार्थे वर्तते खटधातुः अतः तत्र खटति खटतः खटन्ति खटसि खटतः खटतः खटामि खटामि खटाव खटावः खटामः तदनन्तरं लिट् अत्रापि वैरूप्यं भवति आदेशस्य अतः एत्वाभ्यासलोपौ न भविष्यतः एवम् अतः चखाट चखटतुः चखटुः चखटिथ चखटथुः चखट चखाट चखट चखटिव चखटिम लुट् खटिता खटितारौ खटितारः खटितासि खटितास्थः खटितास्थ खटितास्मि खटितास्वः खटितास्मः लृट् खटिष्यति खटिष्यतः खटिष्यन्ति खटिष्यसि खटिष्यथः खटिष्यथः खटिष्यामि खटिष्यावः खटिष्यामः लोट् खटतु खटतात् खटतां खटन्तु खटखटतात् खटतं खटत खटानि खटाव खटाम लङ् अखटत् अखटताम् अखटन् अखटः अखटः अखटतम् अखटत अखटम् अखटाव अखटाम लिङ् खटेत् खटेतां खटेयुः खटेः खटेतं खटेत खटेयं खटेव खटेम आशिलिङ् खट्यात् खट्यास्तां खट्यासुः खट्याः खट्यास्तं खट्यास्त खट्यासं खट्यास्व खट्यास्म लुङ् अखाटीत् अखटीत् अखाटिष्टाम् अखटिष्टाम् अखाटिषुः अखटिषुः अखाटीः अखटीः अखाटिष्टम् अखटिष्टम् अखाटिष्टा अखटिष्टा अखाटिषम् अखटिषम् अखाटिष्व अखटिष्व अखाटिष्म अखटिष्म तदनन्तरं अग्रे वर्तते धातुः व्याख्याता अपि इङ्गितं करोति अणटनृत्तौ इति मूले अस्ति अणटनृत्तौ नृत्तिः नाम नृत्यविशेषः अथवा नृत्यमेव तर्हि तत्र अयं धातुः अणोपदेशः व्याख्याता कथयति अणोपदेशः कथयति चुरादेः एव नाटेः पर्युदासात् अयम् अणोपदेशः एव चुरादौ यः पठितः अणट् इति तस्य एव निषेधः उच्यते सः अणोपदेशः न अतः चुरादिभिन्नः यः वर्तते अयं तु अणोपदेशः इति पूर्वम् अस्माभिः पठितं सम्यक् ततः मूले तस्य रूपाणि न उक्तानि व्याख्याता कथयन् अस्ति प्रणटति नेरगदनदपद इति खलु पूर्वं पठितं नैव उपसर्गस्थात् निमित्तात्
उपसर्गात् सुनोति सुवति इत्यादिना अत्र णत्वं स्यात् एवं किल। सा च णत्वव्यवस्था पूर्वं पठिता, तामेव व्याख्याता स्मारयन् अस्ति, प्रणटति। अस्तु, वयं णोणः इत्यनेन णकारस्य नकारादेशं कृत्वा रूपाणि वदामः। किञ्च णोपदेशास्त्वनर्दनाटे नाथ नाद नन्द नक् नृतः, नक् न नृतः इति पूर्वं पठितं खलु, तदपि अस्माकं बुद्धौ स्यादेव। अतः तस्यैव व्याख्यात्रा सिद्धान्तरूपेण उक्तं किं, चुरादेरेव नाटेः परिदासात् णोपदेशः एव इति। अस्तु, ततः तत्र लट् नटति नटतः नटन्ति नटति नटथः नटतः नटामि नटावः नटामः। लिट् अत्रापि एत्वाभ्यासलोपौ भविष्यतः, यतोहि लिटन्निमित्तीकृत्य णकारस्य नकारादेशः न जातः वर्तते। अतः ननाट नेटतुः नेटुः, नेटिथ नेटथुः नेट, ननाट ननट नेटिव नेटिम, णलुत्तमो वा इत्यपि स्मर्तव्यम्। अस्तु, लुट् नटिता नटितारो नटितारः नटितासि नटितास्थः नटितास्थ नटितास्मि नटितास्वः नटितास्मः। लृट् नटिष्यति नटिष्यतः नटिष्यन्ति नटिष्यसि नटिष्यथः नटिष्यथः नटिष्यामि नटिष्यावः नटिष्यामः। तदनन्तरं लोट् नटतु नटतात् नटतान् नटन्तु नट नटतात् नटतं नट नटत नटानि नटाव नटामा। लङ् अनटत् अनटताम् अनटन् अनटः अनटतम् अनट अनटत अनटम् अनटाव अनटाम। तदनन्तरं विधिलिङ् नटेत् नटेतां नटेयुः नटेः नटेतं नटेत नटेयं नटेव नटेम। आशीर्लिङ् नट्यात् नट्यास्तान् नट्यासुः नट्याः नट्यास्तन् नट्यास्त नट्यासं नट्यास्व नट्यास्म। तदनन्तरं लुङ् अनाटीत् अनटीत् तदेव अतोहलादिर्लघुः इति स्मर्तव्यम्। अनाटिष्टाम् अनटिष्टाम् अनाटिषुः अनटिषुः अनाटीः अनटीः अनाटिष्टम् अनटिष्टम् अनाटिष्ट अनटिष्ट अनाटिषम् अनटिषम् अनाटिष्व अनटिष्व अनाटिष्म अनटिष्म। लृङ् अनटिष्यत् अनटिष्यताम् अनटिष्यन् अनटिष्यः अनटिष्यतम् अनटिष्यत अनटिष्यम् अनटिष्याव अनटिष्याम। तदनन्तरम् अग्रे भवति पीठशब्दसङ्घातयोः इति अस्ति खलु मूले। पिट शब्दार्थे अपि वर्तते सङ्घातार्थे अपि वर्तते इति भावः, नाम शब्दकरणार्थे अपि समूहकरणार्थे अपि वर्तते इति भावः। आम्, तर्हि लघुपदः वर्तते धातुः अयम्, अतः लघुपदगुणः भवति। पेटति पेटतः पेटन्ति पेटसि पेटथः पेटथ पेटामि पेटावः पेटामः। तदनन्तरं लिट् पिपेट पिपिटतुः पिपिटुः पिपेटिथ पिपिटथुः पिपिट पिपेट पिपिटिव पिपिटिम। लोट् पेटिता पेटितारो पेटितारः पेटितासि पेटितास्थः पेटितास्थ पेटितास्मि पेटितास्वः पेटितास्मः। लृट् पेटिष्यति पेटिष्यतः पेटिष्यन्ति पेटिष्यसि पेटिष्यथः पेटिष्यथः पेटिष्यामि पेटिष्यावः पेटिष्यामः। लोट् पेटतु पेटतात् पेटतां पेटन्तु पेटपेटतात् पेटतं पेटत पेटानि पेटाव पेटाम। लङ् अपेटत् अपेटताम् अपेटन् अपेटः अपेटतम् अपेटत अपेटम् अपेटाव अपेटाम। विधिलिङ् पेटेत् पेटेतां पेटेयुः पेटेः पेटेतं पेटेत पेटेयं पेटेव पेटेम। आशीर्लिङ् पिट्यात् पिट्यास्तां पिट्यासुः पिट्याः पिट्यास्तं पिट्यास्त पिट्यासं पिट्यास्व पिट्यास्म। लुङ् अपेटीत् अपेटिष्टाम् अपेटिषुः अपेटीः अपेटिष्टाम् अपेटिष्ट अपेटिषम् अपेटिष्व अपेटिष्म।
अत्र अतो हलादिर्लघुः इति प्रसङ्गः एव नास्ति, यतोहि अत् एव नास्ति तर्हि तस्य प्रवृत्तिरपि न भवति। अत्र तु इकारः वर्तते उपधाभूतः। अस्तु, लृङ्लकारः अपेटिष्यत्, अपेटिष्यताम्, अपेटिष्यन्, अपेटिष्यः, अपेटिष्यतम्, अपेटिष्यत। मध्यमपुरुषः कथम्? अपेटिष्यः, अपेटिष्यतम्, अपेटिष्यत, अपेटिष्यम्, अपेटिष्याव, अपेटिष्याम। सम्यक्। अग्रे धातुः वर्तते, तत्र हठदीप्तौ, एवं खलु? पीठपठितः खलु? हठदीप्तौ इत्यस्ति, दीप्त्यर्थकः अयं। तर्हि कथं रूपाणि? तदेव हठति, हठतः, हठन्ति, हठसि, हठथः, हठथ, हठामि, हठावः, हठामः। अत्र एत्वाभ्यासलोपो न भविष्यतः, यतोहि वैरूप्यादेशः नास्ति। वैरूप्यादेशः वर्तते, अवैरूप्यादेशः नास्ति। नाम अत एकहलमध्यनादेशादिलिट् इत्यस्य निमित्तानि सर्वाणि न सन्ति। अतः तदेव जहाट इति भविष्यति लटि एकवचने प्रथमपुरुषस्य। जहाट, जहटतुः, जहटुः, जहटिथ, जहटथुः, जहट, जहाट, जहट, जहटिव, जहटिम। लोट्। हटिता, हटितारो, हटितारः, हटितासि, हटितास्थः, हटितास्थः, हटितास्मि, हटितास्वः, हटितास्मः। लृट्। हटिष्यति, हटिष्यतः, हटिष्यन्ति, हटिष्यसि, हटिष्यथः, हटिष्यथ, हटिष्यामि, हटिष्यावः, हटिष्यामः। लोट्। हटतु, हटतात्, हटतां, हटन्तु, हट, हटतात्, हटतं, हटत, हटानि, हटाव, हटाम। लङ्। अहटत्, अहटताम्, अहटन्, अहटः, अहटतम्, अहटत, अहटम्, अहटाव, अहटाम। लिङ्। हटेत्, हटेतां, हटेयुः, हटेः, हटेतं, हटेत, हटेयं, हटेव, हटेम। आशिलिङ्। हट्यात्, हट्यास्तां, हट्यासु, हट्याः, हट्यास्तं, हट्यास्त, हट्यासं, हट्यास्व, हट्यास्म। लुङ्। अहाटीत्, अहटीत्, अहाटिष्टाम्, अहटिष्टाम्, अहाटिषुः, अहटिषुः, अहाटीः, अहाटीः, अहाटिष्टम्, अहटिष्टम्, अहाटिष्ट, अहटिष्ट, अहाटिषम्, अहाटिषम्, अहाटिष्व, अहटिष्व, अहाटिष्म, अहटिष्म। तदनन्तरं लृङ् भवति। अहटिष्यत्, अहटिष्यताम्, अहटिष्यन्, अहटिष्यः, अहटिष्यतम्, अहटिष्यत्, अहटिष्यत, अहटिष्यम्, अहटिष्याव, अहटिष्याम। सम्यक्। ततः अग्रे भवति धातुः षट, अवयवार्थे वर्तते। अयं धातुः तदेव षादिः वर्तते। व्याख्याता तु अत्र किमपि न कथयति। अस्तु, मूले अपि रूपं किमपि नोदाहृतं, परन्तु तदेव शोपदेशत्वं वर्तते, अतः धात्वादेशस्य इत्यनेन सत्वम्। अपि च कस्मिन् अर्थे उक्तः? अवयवार्थे उक्तः। तर्हि कथं क्रियापदानि? सटति, सटतः, सटन्ति, सटसि, सटथः, सटथ, सटामि, सटावः, सटामः। तत्र एत्वाभ्यासलोपो अत्र भविष्यतः। ससाट, सेटतुः, सेटुः, सेटिथ, सेटथुः, सेट, ससाट, ससट, सेटिव, सेटिम। ततः लुट्। सटिता, सटितारौ, सटितारः, सटितासि, सटितास्थः, सटितास्थ, सटितास्मि, सटितास्वः, सटितास्मः। लृट्। सटिष्यति, सटिष्यतः, सटिष्यन्ति, सटिष्यसि, सटिष्यथः, सटिष्यथः, सटिष्यामि, सटिष्यावः, सटिष्यामः। लोट्। सटतु, सटतात्, सटतां, सटन्तु, सट, सटतात्, सटतं, सटत, सटानि, सटाव, सटाम। लङ्। असटत्, असटताम्, असटन्, असटः, असटतम्, असटत, असटम्, असटाव, असटाम। विधिलिङ्। सटेत्, सटेतां, सटेयुः, सटेः, सटेतं, सटेत, सटेयं, सटेव, सटेम। आशिलिङ्। सट्यात्, सट्यास्तां, सट्यासुः, सट्याः, सट्यास्तं, सट्यास्त, सट्यासं, सट्यास्व, सट्यास्म। लुङ्। असाटीत्, असटीत्, असाटिष्टाम्, असटिष्टाम्, असाटिषुः, असटिषुः, असाटीः, असटीः, असाटिष्टम्, असटिष्टम्, असाटिष्ट, असटिष्ट, असाटिषम्।
असटिषम् असाटिष्व असटिष्व असाटिष्म असटिष्म लृट् असटिष्यत् असटिष्यताम् असटिष्यन् असटिष्यः असटिष्यतम् असटिष्यत असटिष्यम् असटिष्याव असटिष्याम। तदनन्तरम् अग्रे धातुः वर्तते लुट विलोडने। तर्हि पश्यन्तु, लुट् इति लकारोऽपि वर्तते, धातुरपि अस्ति। एवमेव लट् अस्माभिः लकारः अपि पठ्यते, लट् इति धातुः अपि अस्माभिः प्रायः गतपाठे वा विगतपाठे क्वचित् पठितः। अस्तु, लुट् विलोडनार्थे अस्ति धातुः, लघुपदः अस्ति, अतः तत्र तत्र सत्सु निमित्तेषु लघुपदगुणः स्मर्तव्यः। अतः व्याख्याता कथयति, मूले उच्यते डान्तोऽयमित्येके, नाम अपरे अत्र लुड् इत्यपि वदन्ति, परन्तु ग्रन्थकारस्तु लुट् इत्येव पठन् अस्ति। अतः लुट् इत्यस्य रूपाणि वदामः। लोटति लोटतः लोटन्ति लोटसि लोटत्थः लोटत्थः लोटामि लोटावः लोटामः। ततश्च लुलोट लुलुटत्तुः लुलुटुः लुलोटिथ लुलुट लुलुटत्थुः लुलुट लुलोट लुलुटिव लुलुटिम। ततः लोटिता लोटितारो लोटितारः लोटितासि लोटितास्थः लोटितास्थ लोटितास्मि लोटितास्वः लोटितास्मः लृट् लोटिष्यति लोटिष्यतः लोटिष्यन्ति लोटिष्यसि लोटिष्यथः लोटिष्यतः लोटिष्यामि लोटिष्यावः लोटिष्यामः लोट् लोटतु लोटतात् लोटतां लोटन्तु लोट लोटतात् लोटतं लोटत लोटानि लोटाव लोटाम लङ् अलोटत् अलोटताम् अलोटन् अलोटः अलोटतम् अलोटत अलोटम् अलोटाव अलोटाम। सम्यक्। ततः विधिलिङ्ग् एवं लोटेत् लोटेतां लोटेयुः लोटेः लोटेतं लोटेत लोटेयं लोटेव लोटेम। आशीर्लिङ्ग् लुट्यात् लुट्यास्तां लुट्यासुः लुट्याः लुट्यास्तं लुट्यास्त लुट्यासं लुट्यास्व लुट्यास्म लुङ् अलोटीत अलोटिष्टाम् अलोटिषुः अलोटीः अलोटिष्टम् अलोटिष्ट अलोटिषम् अलोटिष्व अलोटिष्म। तदनन्तरं लृङ् अलोटिष्यत् अलोटिष्यताम् अलोटिष्यन् अलोटिष्यः अलोटिष्यतम् अलोटिष्यत अलोटिष्यम् अलोटिष्याव अलोटिष्याम। तदनन्तरं लट् लोडति लोडतः लोडन्ति नैव एवं सम्पन्नं डकारान्तत्वेनापि उक्तं खलु डान्तोऽयमित्येके। तेषां मते लोडति लोडतः लोडन्ति लोडसि लोडतः लोडतः लोडामि लोडावः लोडामः लिटि लुलोड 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 लुलुडतुः लुलुडुः लुलोडिथ लुलुडथुः लुलुड लुलोड लुलुडिव लुलुडिम लङ् अनैव लुट् लोडिता लोडितारो लोडितारः लोडितासि लोडितास्थः लोडितास्थ लोडितास्मि लोडितास्वः लोडितास्मः लृट् लोडिष्यति लोडिष्यतः लोडिष्यन्ति लोडिष्यसि लोडिष्यथः लोडिष्यतः लोडिष्यामि लोडिष्यावः लोडिष्यामः। तदनन्तरं लोट् लोडत् लोडतात् लोडतां लोडन्तु लोड लोडतात् लोडता लोडतं लोडत लोडानि लोडाव लोडामः लङ् अलोडत् अलोडताम् अलोडन् अलोडः अलोडतम् अलोडत अलोडम् अलोडाव अलोडाम लिङ् लोडेत् लोडेतां लोडेयुः लोडेः लोडेतं लोडेत लोडेयं लोडेव लोडेम। आशीर्लिङ् लुड्यात् लुड्यास्तां लुड्यासुः लुड्याः लुड्यास्तं लुड्यास्त लुड्यासं लुड्यास्व लुड्यास्म लुङ् अलोडीत् अलोडिष्टाम् अलोडिषु अलोडीः अलोडिष्टम् अलोडिष्ट अलोडिषि नैव अलोडिषम् अलोडिष्व अलोडिष्म लृङ् अलोडिष्यत् अलोडिष्यताम् अलोडिष्यन् अलोडिष्यः अलोडिष्यत् अलोडिष्यत् अलोडिष्यः अलोडिष्यतम् अलोडिष्यत अलोडिष्यम् अलोडिष्याव अलोडिष्यामः इति। अग्रे वर्तते मूले चिट इति अस्ति खलु चिट परप्रेष्ये एवं खलु नाम अपरस्य प्रेष्यः प्रेष्यः नाम प्रेषणसम्बद्धविशेषः लघुपदगुणः भविष्यति यतो हि लघुपदः धातुः अस्ति।
सत्सु निमित्तेषु। अतः चेटति चेटतः चेटन्ति चेटसि चेटथः चेटथः चेटामि चेटावः चेटामः। लिटि चिचेट चिचिटतुः चिचिटुः चिचेटिथ चिचिटथुः चिचिट चिचेट चिचिटिव चिचिटिम। लोट चेटिता चेटितारो चेटितारः चेटितासि चेटितास्थः चेटितास्थ चेटितास्मि चेटितास्वः चेटितास्मः। लृट् चेटिष्यति चेटिष्यतः चेटिष्यन्ति चेटिष्यसि चेटिष्यतः चेटिष्यतः चेटिष्यामि चेटिष्यावः चेटिष्यामः। लोट चेटतु चेटतात् चेटतां चेटन्तु चेटचेटतात् चेटतं चेटत चेटानि चेटाव चेटामा। लङ् अचेटत् अचेटताम् अचेटन् अचेटः अचेटतम् अचेटत अचेटम् अचेटाव अचेटामा। लिङ् चेटेत् चेटेतां चेटेयुः चेटेः चेटितं चेटेत चेटेयं चेटेव चेटेम। आशिलिङ् लकारः चिट्ट्या चिट्ट्यास्तां चिट्ट्यासु चिट्ट्याः चिट्ट्यासं चिट्ट्यास चिट्ट्यासं चिट्ट्यासु चिट्ट्यास्म। लुङ् अचेटीत् अचेटिष्टाम् अचेटिषुः अचेटीः अचेटिष्टम् अचेटिष अचेटिष्ट अचेटिषम् अचेटिष्व अचेटिष्म। लृङ् अचेटिष्यत् अचेटिष्यताम् अचेटिष्यन् अचेटिष्यः अचेटिष्यतम् अचेटिष्यत अचेटिष्यम् अचेटिष्याव अचेटिष्याम। तदनन्तरं मूले धातुः वर्तते विट। विटशब्दे शब्दकरणार्थे अयं धातुः भवति। अतः तदेव वेटति वेटतः वेटन्ति लघुवधुगुणः भविष्यति अत्रापि। वेटति वेटतः वेटन्ति वेटसि वेटथः वेटथ वेटामि वेटावः वेटामः। लिटि विवेट विविटतुः विविटुः विवेटिथ विविटथुः विविट विवेट विविटिव विविटिम। लोट वेटिता वेटितारो वेटितारः वेटितासि वेटितास्थः वेटितास्थ वेटितास्मि वेटितास्मः वेटितास्मि वेटितास्वः वेटितास्मः। लृट् वेटिष्यति वेटिष्यतः वेटिष्यन्ति वेटिष्यसि वेटिष्यतः वेटिष्यतः वेटिष्यामि वेटिष्यावः वेटिष्यामः। लोट वेटतु वेटतात् वेटतां वेटन्तु वेटतात वेटतं वेटत वेटानि वेटाव वेटामः। लङ् अवेटत अवेटताम् अवेटन् अवेटः अवेटतम् अवेटत अवेटम् अवेटाव अवेटाम। विधिलिङ् वेटेत् वेटेतां वेटेयुः वेटेः वेटेतं वेटेत वेटेयं वेटेव वेटेम। आशीर्लिङ् विट्यात् विट्यास्तां विट्यासुः विट्याः विट्यास्तं विट्यास विट्यासं विट्यास्व विट्यास्म। लुङ् अवेटीत् अवेटिष्टाम् अवेटिषुः अवेटीः अवेटिष्टम् अवेटिष्ट अवेटिषम् अवेटिष्व अवेटिष्म। लृङ् अवेटिष्यत् अवेटिष्यताम् अवेटिष्यन् अवेटिष्यः अवेटिष्यतम् अवेटिष्यत अवेटिष्यम् अवेटिष्याव अवेटिष्याम। सम्यक्। अग्रे वर्तते बिट इति। बिट आक्रोशे कथयति बशादिः नाम बश् प्रत्याहारादिः अयं धातुः वर्तते नाम बकारः आरम्भे वर्तते इत्यर्थः। हिट इत्येके नाम हिट अर्थे अपि इदं वर्तते नाम हिट रूपेणापि अयं धातुः आक्रोशार्थे पठ्यते इति भावः। सम्यक्। अतः बिट धातुम् आदाय रूपाणि वदामः। बिटति बिटतः बिटन्ति बिटसि बिटतः बिटथ बिटामि बिटावः बिटामः। तदनन्तरं लिट् बिबेट् बिबेट बिबिटतुः बिबिटुः बिबेटिथ बिबिटथुः बिबिट बिबेट बिबिटिव बिबिटिम। तदनन्तरं लोट् बेटिता बेटितारो बेटितारः बेटितासि बेटितास्थ बेटितास्थ बेटितास्मि बेटितास्वः बेटितास्मः। लृट् बेटिष्यति बेटिष्यतः बेटिष्यन्ति बेटिष्यसि बेटिष्यथः बेटिष्यतः बेटिष्यामि बेटिष्यावः बेटिष्यामः। ततः लोट् बेटतु बेटतात् बेटतां बेटन्तु बेटतात बेटतं बेटत बेटानि बेटाव बेटाम। लङ् अबेटत् अबेटताम् अबेटन् अबेटः अबेटतम् अबेटत अबेटम् अबेटाव अबेटाम। विधिलिङ् बेटेत् बेटेतां बेटेयुः बेटेः बेटेतं बेटेत बेटेयं बेटेव बेटेम। आशीर्लिङ् बिट्यात् बिट्यास्तां बिट्यासुः बिट्याः बिट्यास्तं बिट्यास्त बिट्यासं बिट्यास्व बिट्यास्म। ततश्च लुङ् अबेटीत् अबेटिष्टाम् अबेटिषुः अबेटीः अबेटिष्टम् अबेटिष्ट अबेटिषम् अबेटिष्व अबेटिष्म। लृङ् अबेटिष्यत् अबेटिष्यताम् अबेटिष्यन् अबेटिष्यः अबेटिष्यतम् अबेटिष्यत अबेटिष्यम् अबेटिष्याव अबेटिष्याम। हिट् इति धातुं
अन्येषां मते यदि पश्यामः तदा हेटति हेटतः हेटन्ति हेटसि हेटत्थः हेटथः हेटामि हेटावः हेटामः लिटि जिहेट जिहिटतुः जिहिटुः जिहेटिथ जिहिटत्थुः जिहिट जिहेट जिहिटिव जिहिटिम लोट् हेटिता हेटितारो हेटितारा हेटितासि हेटितास्ता हेटितास्ता हेटितास्मि हेटितास्वः हेटितास्मः लृट् हेटिष्यति हेटिष्यतः हेटिष्यन्ति हेटिष्यसि हेटिष्यथः हेटिष्यतः हेटिष्यामि हेटिष्यावः हेटिष्यामः लोट् हेटतु हेटतात् हेटतां हेटन्तु हेट हेटतात् हेटतं हेटत हेटानि हेटाव हेटामः हेटाम लङ् अहेटत् अहेटताम् अहेटन् अहेटः अहेटतम् अहेटत अहेटम् अहेटाव अहेटाम लिङ् हेटेत् हेटेतां हेटेयुः हेटेः हेटितं हेटित हेटेयं हेटेव हेटेम तदनन्तरं तत्र अग्रे वर्तते आशीर्लिङ् हिट्यात् हिट्यास्तां हिट्यासु हिट्याः हिट्यास्तं हिट्यास्त अत्र लघुपदगुणः न भवति इति वयं जानीमः यासुटः कित्वात् हिट्याः हिट्यास्तं हिट्यास्त हिट्यासं हिट्यास्व हिट्यास्म लुङ् अहेटित् अहेटिष्टाम् अहेटिषुः अहेटिः अहेटिष्टम् अहेटिष्ट अहेटिषम् अहेटिष्व अहेटिष्म लृङ् अहेटिष्यत् अहेटिष्यत् अहेटिष्यताम् अहेटिष्यन् अहेटिष्यः अहेटिष्यतम् अहेटिष्यत अहेटिष्यम् अहेटिष्याव अहेटिष्याम सम्यक् अग्रे वर्तते इट कीटकटी गतौ व्याख्याता कथयति कटे वर्षावर्णयोः इति कटिः पूर्वम् एदित् पठितः इह इदित् पठ्यते गत्यर्थकः एवं खलु पूर्वं तु कटे इति वर्षावर्णयोः इति पठितः अर्थभेदोऽपि अस्ति खलु अत्र कटी इति ईदित् पठ्यते सम्यक् व्याख्याता कथयति एदित्वाभावात् हन्यन्तक्षणिति वृद्धिनिषेधो न भवति अस्तु तस्य लुङ् एव पश्यामः आदौ लुङः पूर्वं यानि रूपाणि उक्तानि तानि पश्यामः यानि यानि रूपाणि भवन्ति तानि वदामः अस्तु तत्तु कटी इत्यस्मिन् विषये खलु अतः आदौ इट् अस्ति तदनन्तरं किट् अस्ति तदनन्तरं कटी इति अस्ति अतः इट् किट् इत्यनयोः गत्यर्थकयोः रूपाणि आदौ वदामः इट् लघुपदः वर्तते अतः गुणः तत्र भवति ततश्च ए ति नाम शप् शप् भवति अतः ए इत्यस्य स्थाने एचो एवायावः इत्यनेन सूत्रेण अयादेशः भवति एवं खलु परन्तु कस्य अत्र मूले किमुच्यते नैव नैव अत्र नास्ति सः विषयः इट् किट् कटी इति अयं तु इट् इत्यत्र चेत् लघुपदगुणत्वात् इट इति अस्ति खलु अकारस्य इति संज्ञा भवति इट् इति अवशिष्यते अतः प्रकृते इट् धातोः तत्र लटि प्रथमपुरुषस्य एकवचने तावत् एटति इति रूपं स्यात् एवं खलु पश्यन्तु इट् तिप् शप् इट् त पुगन्तरूपस्य जतिनेन गुणः भवति एटति इत्येवं रूपं भवति अतः एतानि रूपाणि आदौ वदामः एटति एटतः एटन्ति एटसि एटथः एटतः एटामि एटावः एटामः सम्यक् इदानीं लिटि तत्र अभ्यासस्य सवर्णे इति सूत्रम् अस्माभिः स्मर्तव्यम् इयङादेशः तेन भवति सम्यक् कथम् इट् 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 इयङादेशः इय इट् पुगन्तरूपगुणः इय एट् इयेट सम्यक् तच्च एकवचने एव भवति तत्र उक्तं खलु तत्र किमुक्तमिति चेत् अभ्यासस्य इवर्णो वर्णयोः इयौ स्तः असवर्णे अचि परतः असवर्णः अचेव परतः अपेक्षितः वर्तते तदा एव इत्युच्यते
सम्यक्। अस्तु, तर्हि प्रकृते तु गुणः भवति, अतः असवर्णः अच् परतः लभ्यते। द्विवचने बहुवचने च गुणः न भवति, अतः असवर्णः अच् परतः न लभ्यते। अतः तत्र सवर्णदीर्घ एव भवति। अतः प्रथमपुरुषस्य एकवचने एव अयम् आदेशः। अतः इयेट ईटतुः ईटुः एवं रूपाणि। इयेटिथ ईटथुः ईट, इयेट ईटिप ईटिम, एवं खलु। एवं रूपाणि अत्र ज्ञेयानि। लुटि एटिता एटितारो एटितारः एटितासि एटितास्तः एटितास्थ एटितास्मि एटितास्वः एटितास्मः। लृट् एटिष्यति एटिष्यतः एटिष्यन्ति एटिष्यसि एटिष्यतः एटिष्यतः एटिष्यामि एटिष्यावः एटिष्यामः। लोट् एटतु एटतात् एटताम् एटन्तु एट एटतात् एटतम् एटत एटानि एटाव एटाम। लङि वृद्धिः आडागमः वृद्धिश्च। ऐटत् ऐटताम् ऐटन् ऐटः ऐटताम् ऐटतम् ऐटत ऐटम् ऐटाव ऐटाम। तदनन्तरम् आशीर्लिङ् एवं खलु। नैव विधिलिङ् एटेत् एटेताम् एटेयुः एटेः एटेतम् एटेत एटेयम् एटेव एटेम। तदनन्तरम् आशीर्लिङ्गकारः इट्यात् इट्यास्ताम् इट्यासुः इट्याः इट्यास्तम् इट्यास्त इट्यासम् इट्यास्व इट्यास्म। लुङ् ऐटीत् ऐटिष्टाम् ऐटिषुः ऐटीः ऐटिष्टम् ऐटिष्ट ऐटिषम् ऐटिष्व ऐटिष्म। लृट् लृङ् ऐटिष्यत् ऐटिष्यताम् ऐटिषन् ऐटिषः ऐटिषतम् ऐटिषत ऐटिषम् ऐटिष्याव ऐटिष्याम। सम्यक्। एवं रूपाणि इट् इत्यस्य भवन्ति। अधुना किट् इत्यस्य रूपाणि अपि वदामः। किट् धातुः अपि अयं लघुपदः वर्तते, अतः लघुपदगुणः भविष्यति सत्सु निमित्तेषु। अतः तदेव केटति केटतः केटन्ति केटसि केटथः केटथः केटामि केटावः केटामः। लिटि चिकेट चिकिटतुः चिकिटुः चिकेटिथ चिकिटथुः चिकिट चिकेट चिकिटिव चिकिटिम एवं रूपाणि अत्र द्रष्टव्यानि। तदनन्तरं लृटि नैव लुटि केटिता केटितारो केटितारः केटितासि केटितास्थः केटितास्थ केटितास्मि केटितास्वः केटितास्मः। ततः लृट् केटिष्यति केटिष्यतः केटिष्यन्ति केटिष्यसि केटिष्यथः केटिष्यथः केटिष्यामि केटिष्यावः केटिष्यामः। ततः लोट् केटतु केटतात् केटतां केटन्तु केटकेटतात् केटतं केटत केटानि केटाव केटामः केटाम। लङ् अकेटत् अकेटताम् अकेटन् अकेटः अकेटतम् अकेटत अकेटम् अकेटाव अकेटामः। विधिलिङ् केटेत् केटितां केटेयुः केटेः केटितं केटेत केटेयं केटेव केटेम। आशीर्लिङ् किट्यात् किट्यास्तां किट्यासुः किट्याः किट्यास्तं किट्यास्त किट्याः किट्यासं किट्यास्व किट्यास्म। लुङ् अकेटित् अकेटिष्टाम् अकेटिषुः अकेटिः अकेटिष्टम् अकेटिष्ट अकेटिषम् अकेटिष्व अकेटिष्म। लृङ् अकेटिष्यत् अकेटिष्यताम् अकेटिष्यन् अकेटिष्यः अकेटिष्यताम् अकेटिष्यतम् अकेटिष्यत अकेटिष्यम् अकेटिष्याव अकेटिष्याम। अग्रे व्याख्याता नाम कटि इति धातुः वर्तते अग्रे खलु। कटि गतौ तस्य एकं रूपं प्रदत्तम् अस्ति खलु महोदय, कटति। अतः कटति इत्यादीनि रूपाणि एकवारं वदामः। कटति कटतः कटन्ति कटसि कटतः कटतः कटामि कटावः कटामः। तदनन्तरं लिट् चकाट चकटतुः चकटुः चकटिथ चकटथुः चकट चकाट चकट चकटिव चकटिम। लुट् कटिता कटितारो कटितारः कटितासि कटितास्थ कटितास्थ कटितास्मि कटितास्वः कटितास्मः। लृट् कटिष्यति कटिष्यतः कटिष्यन्ति कटिष्यसि कटिष्यथः कटिष्यतः कटिष्यामि कटिष्यावः कटिष्यामः। लोट् कटतु कटतात् कटतां कटन्तु कटकटतात् कटतं कटतकटानि कटाव कटाम। लङ् अकटत् अकटताम् अकटन् अकटः अकटतम् अकटत अकटम् अकटाव अकटाम। तदनन्तरं लिङ् कटेत् कटेतां कटेयुः कटेः कटेतं कटेत कटेयं कटेव कटेम। आशीर्लिङ् कट्यात् कट्यास्तां कट्यासुः कट्याः कट्यास्तं कट्यास्त कट्यासं कट्यास्व कट्यास्म। लुङ्
अकाटीत् अकटीत् अकाटिष्ठाम् अकटिष्ठाम् अकाटिषुः अकटिषुः अकाटीः अकटीः अकाटिष्ठम् अकटिष्ठम् अकाटिष्ठ अकटिष्ठ अकाटिषम् अकटिषम् अकाटिष्व अकटिष्व अकाटिष्म अकटिष्म अनन्तरं लृङ् अकटिष्यत् अकटिष्यताम् अकटिष्यन् अकटिष्यः अकटिष्यतम् अकटिष्यत अकटिष्यम् अकटिष्याव अकटिष्याम। तदनन्तरं तत्र अग्रे वर्तते धातुः कटि। नैव अग्रे विचाराः सन्ति कथयति व्याख्याता कटे वर्षावरणयोः इति कटिः पूर्वं एदित् पठितः। इह ईदित् पठ्यते नाम कटि एषः एदित्वाभावात् हन्यन्तक्षण इति वृद्धिनिषेधो न अकटीत् अकटाटीत् इति सर्वम् उक्तं। नाम इमानि रूपाणि उक्तानि अस्माभिः। अस्तु अग्रे किं कथयति ननु तर्हि कटे इत्येव कुतो न पठ्यते इत्यतः आहा नाम वृद्धिः अत्र वृद्धिनिषेधः न भवति एवं खलु हन्यन्तक्षणे इति इत्यादिना। तर्हि कट इत्येव कुतो न पठ्यते आमां कटे इति न कट कट इति कट इत्येव तत्र गुणः वर्तते सः कट इत्येव कुतः न पठ्यते वा न वा इटकट तत्र कथम् इटुकिटकटी इटुकिटकटी इति कथनापेक्षया इटुकिटकट इति उच्यतां कटधातोः अकटीत् अकाटीत् इति सर्वं लप्स्यते खलु इत्यतः आह ईकारः इति मूले पश्यन्तु अत्र अस्ति विशेषः कश्चन किं कथयति ईकारः श्वीदितो निष्ठायाम् इति इणनिषेधः अर्थः नाम निष्ठाप्रत्यये परतः इडागमः न भवतु तदर्थम् ईदित्करणम् अत्र वर्तते इति कथयति कटीति ह्रस्वान्तपाठं मत्वा इदित्वान्नुमीकृते अनुस्वारे परसवर्णे च कण्टतीति वदन्ति इत्यर्थः केचित्विति मूले पश्यन्तु केचित्तु इदितं मत्वा नुमि कृते कण्टतीत्यादि वदन्ति इति भावः सम्यक्। अतः तानि अपि रूपाणि एकवारं वदामः कण्टति कण्टतः कण्टन्ति कण्टसि कण्टथः कण्टतः कण्टामि कण्टावः कण्टामः लिट् चकण्ट चकण्टतुः चकण्टुः चकण्टितः चकण्टथुः चकण्टा चकण्टिव चकण्टि चकण्ट चकण्टिव चकण्टिम लुट् कण्टिता कण्टितारो कण्टितारः कण्टितासि कण्टितास्थः कण्टितास्थ कण्टितास्मि कण्टितास्वः कण्टितास्मः लृट् कण्टिष्यति कण्टिष्यतः कण्टिष्यन्ति कण्टिष्यसि कण्टिष्यथः कण्टिष्यथः कण्टिष्यामि कण्टिष्यावः कण्टिष्यामः लोट् कण्टतु कण्टतात् कण्टतां कण्टन्तु कण्टकण्टतात् कण्टतं कण्टतकण्टानि कण्टाव कण्टाम लङ् कण्टत् अकण्टताम् अकण्टन् अकण्टः अकण्टतम् अकण्टत अकण्टम् अकण्टाव अकण्टाम लिङ् कण्टेत् कण्टेतां कण्टेयुः कण्टेः कण्टेतं कण्टित कण्टेयं कण्टेव कण्टेम आशिलिङ् कण्ट्यात् कण्ट्यास्तां कण्ट्यासो कण्ट्याः कण्ट्यास्तं कण्ट्यास्त कण्ट्यासं कण्ट्यास्व कण्ट्यास्म लङ् लुङ् अकण्टीत् अकण्टिष्ठाम् अकण्टिषुः अकण्टीः अकण्टिष्ठम् अकण्टिष्ठ अकण्टिषम् अकण्टिष्व अकण्टिष्म लृङ् अकण्टिष्यत् अकण्टिष्यताम् अकण्टिष्यन् अकण्टिष्यः अकण्टिष्यतम् अकण्टिष्यत अकण्टिष्यम् अकण्टिष्याव अकण्टिष्याम सम्यक्। अग्रे कथयति अन्ये त्विति उदाहरन्तीत्यन्वयः मूले पश्यन्तु अन्ये तु इ ई इति प्रश्लिष्य अयति इयाय इयतुः इयुः इययिथ इयेथ इय इयाय इयय दीर्घस्य तु इजादेशश्च गुरुमतो नृच्छो एवं खलु इजादेश्च गुरुमतो नृच्छः इत्यामि अयाञ्चकार इत्यादि उदाहरन्ति। अत्र विशेषः अस्ति अन्येषां मते कश्चन नाम अन्ये अत्र मूले पश्यन्तु अन्ये तु इ ई इति प्रश्लिष्य नाम कटी इति धातुः वर्तते ईदित् तत्र कटी कटी एतदनन्तरम् इ तदनन्तरम् ई इति अतिरिक्तं धातुद्वयम् इतोपि कल्पयन्ति इति भावः। अतः तत्र एकम् इ इति धातुं पठन्ति एकञ्च इ इत्यपि धातुः वर्तते नाम कटी इत्यत्र त्रयः धातवः वर्तन्ते कटी इति तदनन्तरम्
इ इति तदनन्तरम् इ इति एते त्रयः धातवः वर्तन्ते इति भावः। अतः तत्र कथयति अयति नाम कथयति प्रश्लिष्य नाम कटि इत्यनन्तरं तद् व्याख्याता स्पष्टीकुर्वन् अस्ति। कटि इत्यनन्तरम् इ इति धातुद्वयम् ओह् नाम ते कटि इति न अङ्गीकुर्वन्ति। कटि इति ह्रस्वान्तं तदेव नाम इदित् एकः धातुः तदनन्तरम् इ इति अपरः धातुः इ इति च अपरः धातुः इति त्रयः धातवः अत्र भवन्ति इति केचन कथयन्ति। ईदित्तु अत्र नास्ति इति कथयन्ति। कथयति धातुद्वयं सवर्णदीर्घेण प्रश्लिष्य निर्दिष्टमिति भावः। अयति कथयति इधातोः लटि शपि गुणे अयादेशः इति भावः। अतः कथं रूपाणि अयति अयतः अयन्ति अयसि अयथः अयथ अयामि अयावः अयामः लिटि यायेति व्याख्यातगति णले णलि द्वित्वे वृद्धौ आयादेशे अभ्यासस्यासवर्णे इति इयङ् इत्यनेन इयङादेशः भवति। अतः इया या इति अग्रे कथयति इयतुः इकारोत्र ह्रस्वः तथा हि इ अतुस् इति स्थिते कित्वादगुणाभावे द्विर्वचने च इति निषेधात् यणभावे इ इत्यस्य द्वित्वे इ अतुसि इति स्थिते सवर्णपरकत्वाभावात् अभ्यासस्य इयणाभावे सति वारणादाङ्गं बलीयः इति सवर्णदीर्घं बाधित्वा एरनेकाचोसंयोगपूर्वस्य इति उत्तरखण्डस्य यणि इयतुरिति रूपं सम्यक् इति भावः। द्विवचने तु इयुः इति एते सर्वे विचाराः पूर्वं पठिताः वर्तन्ते। अतः अत्र विशेषेण किमपि व्याख्यातमिति नास्ति। व्याख्याता एव व्याख्याता कृता वर्तते सम्यक्। अतः इयाय इयतुः इयुः इति प्रथमपुरुषस्य रूपाणि भवन्ति। अग्रे कथयति इधातोः भारद्वाजनियमात् थलिवेट् थलिपरतः विकल्पेन इडागमः भवति इति पठितं खलु। अतः इययिथ विवयिथ इतिवत् इययिथ विवेथ इतिवत् इयेथ इति रूपद्वयं तत्र तु त्रीणि आसन् यतोहि अजेर्वि इति आदेशः विकल्पेन आसीत्। अतः अस्तु तर्हि वेट् अतः इययिथ इयेथ इति मध्यमपुरुषस्य एकवचने इटिरूपाणि भवन्ति। तदेव कथयति तत्र इटपक्षे रूपमाः इययिथेति कथयति थलिद्वित्वे इटिपित्वेन कित्वा भावात् गुणे अयादेशे अभ्यासस्य इयङ् भवति इति भावः। क्व इययिथ इत्यत्र कथयति न च अचः परस्मिन् पूर्वविधौ इति गुणस्य स्थानिवत्वेन असवर्णपरत्वाभावात् कथम् अभ्यासस्य इयङ् इति वाच्यं कथयति असवर्णग्रहणसामर्थ्यादेव स्थानिवत्वात् प्रसक्तेः नाम स्थानिवद्भावः अत्र असवर्णग्रहणसामर्थ्यादेव प्रकृते न भवति इति भावः। एवं खलु क्व इदं चिन्त्यमानमस्ति मध्यमपुरुषस्य एकवचने इदं चिन्त्यमानं वर्तते सम्यक् कथयति एवं च णलि इयाय इत्यत्रापि वृद्धेर्न स्थानिवत्वम् इयाय इत्यत्रापि वृद्धेः स्थानिवत्वं न भवति स्थानिवद्भावः न भवति इति भावः। इदं पूर्वमपि विचारितमिति स्मरामि। तर्हि इडाभावे रूपमाः इयेथेति मूले इयेथ इत्युक्तं खलु कथयति थलिदित्वे कृते अभ्यासस्य इयङ् सम्यक् अथुसि इयथुः इति भवति इति भावः। अथुसि इयथुः अपि च बहुवचने किं भविष्यति इयथुः इयत्था एवं खलु इयथ इति न इय इय इत्येव वा न इययिथ इयेथ इति तु एकवचने मध्यमपुरुषस्य एकवचने अथुसि परतः इयथुः इति रूपं बहुवचने च इय इति रूपं यतोहि अय इति अ इति आदेशः भवति खलु थ इत्यस्य स्थाने परस्मैपदानां नरथुसु स्थलतुसु नर्ममाः इति। इतः अग्रे अन्यानि रूपाणि अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तु ते पञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च बुहादिप्रकरणस्य अस्य 85तमः पाठः एषः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।